शुक उवाच वरीयानेषते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः श्रोतव्यानीह राजेन्द्रनृणां सन्ति सहस्रशः अपश्यतामात्मतत्त्वं गृहेषु गृहमेधिनाम् निद्रया ह्रियते नक्तं व्यवायेन नवं वयः दिवाचार्थे हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादिष्वात्मदैन्येष्वसत्स्वपि तेषु प्रसक्तो निधनं पश्यन्नपि न पश्यति तस्माद्भारत सर्वात्मा भगवान् हरिरीश्वरः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम् एतावान् सांख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसामन्ते नारायणस्मृतिः प्रायेण मुनयो राजन्निवृत्ता विधिनिषेधतः नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम् परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्ष आख्यानं यदधीतवान् तदहन्तेऽभिधास्यामि महापूरुषिको भवान् यत्र श्रद्दधतामाशु स्यान्मुकुन्दे मतिः सती एतन्निर्विद्यमानानामिच्छतामकुतो भयम् योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम् किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह परं मुहूर्तं विदितं घटते श्रेयसे यतः खट्वाङ्गो नाम राजर्षिः ज्ञात्वे यत्तामिहायुषः मुहूर्तात् सङ्गमुत्सृज्य गतवानभयं हरिम् तवाप्येतर्हि कौरव्यसप्ताहं जीवितावधिः उपकल्पय तत्सर्वं यत्तावत्साम्परायिकम् अन्तकाले तु पुरुष आगते गतसाध्वसः छिन्द्यादसङ्गशस्त्रेण स्पृहान् देहेऽनुये च तम् गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धं त्रिवृद्ब्रह्माक्षरं परम् मनो यच्छेज्जितश्वासो ब्रह्मबीजमनुस्मरन् नियच्छेद्विषयेभ्योक्षान्मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धिया तत्रैकावयवं ध्यायेदव्युच्छिन्नेन चेतसा मनो निर्विषयं युन्त्वा ततः किञ्चिन्न संस्मरेत् पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलम् यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलम् श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धिया विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसाम् यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च यत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे रसातलम् महातलं विश्वसृजः सुगुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वे जानुनी सुतलं विश्वमूर्तेरुरुद्वयं वितलं चातलं च
महीतलं तज्जघनं महीपते नभस्तलन्नाभिसरो गृणन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहर्वदनं वैजनोऽस्य तपोरराटिं विदुरादिपुंसः सत्यन्तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरस्य कर्णौ दिशः श्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणं च गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहनी उभे च तद्भ्रूविजृम्भः परमेष्ठिधिष्ण्यमापोऽस्य तालूरस एव जिह्वा छन्दांस्यनन्तस्य गिरो गृणन्ति दंष्ट्रार्यमेन्दूडुगणाद्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधर एव लोभो धर्मस्तनो धर्मपथश्च पृष्ठः कस्तस्य मेढ्रं वृषणौ च मित्रः कुक्षिः समुद्रा गिरयोस्थिसङ्घाः नद्योऽस्य नाड्योऽथ तनूरुहाणि महीरुहा विश्वतनोर्नृपेन्द्र अन्नं च वीर्यं श्वसितं मातरिष्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्ये कुरुवर्यभूम्नः अव्यक्तमाहुर्हृदयं मनस्तु स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं मतिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रः अश्वाश्वतर्युष्ट्रगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वचांसि तद्व्याहरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरस्वरस्मृतिर्ह्यसुरानीकवीर्यः ब्रह्माननः क्षत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः स्वाहा स्वधा वीर्यगुणोपपन्नो हव्यात्मकः कर्मवितानयोगः इयानसावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्ठे मनस्वबुद्ध्या न यतोऽस्ति किञ्चित् शुक उवाच एवं पुरा धारणयात्मयो निर्नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्जेदममोघदृष्टिर्यथाप्ययात् प्राग्व्यवसायबुद्धिः शब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दतेऽर्थान् मायामये वासनयाशयानः अतः कविर्नामसु यावदर्थः स्यादप्रमत्तो व्यवसायबुद्धिः सिद्धेन्यथार्थेन यतेत तत्तत्परिश्रमं तत्र समीक्षमाणः सत्याङ्क्षितौ किङ्कशिपोः प्रयासैर्बाहौ स्वसिद्धे ह्युपबर्हणैः किम् सत्यञ्जलौ किं पुरुपर्णपात्रैर्दिग्वस्त्रलाभे सति किन्दुकूलैः चीराणि किं पथि न सन्ति दिशन्ति भिक्षान्नो वाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन् रुद्धा गुहाः किमवधूतसुहृन्न कृष्टः कस्माद् भजन्ति कवयो धनदुर्मदान्धान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवाननन्तः तन्निर्वृतो नियतार्थो भजेत संसारहेतु परमश्च यत्र स सर्वविधृद्यनुभूश्च सर्व आत्मा यथा सुप्तजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत सर्वात्मनातोऽन्यत आत्मघातः कस्तन्त्वनादृत्य परानुचिन्तामृते पशुत्वमसतीन्नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणम् केचित् स्वदेहान्तरहृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तम् चतुर्भुजं कञ्जरथाङ्गशङ्खगदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रन्नलिनायते क्षणं कदम्बकिञ्जल्कपिशङ्गवाससम् लसन्महाहारहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम् उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवम् श्रीलक्षणं कौस्तुभरत्नकन्धरमम्लानलक्ष्म्या वनमालयाञ्चितम् विभूषितं मेखलयाङ्गुलीयकैर्महाधनैर्नूपुरकङ्कणादिभिः
स्निग्धामलैः कुञ्चितनीलकुन्तलैर्विरोचमाना ननः सपेशलम् अदीनलीलाहसिते क्षणोल्लसद्भ्रूभङ्गसंसूचितभूर्यनुग्रहम् ईक्षेत चिन्तामयमेनमीश्वरं यावन्मनोद्धारणयावतिष्ठते एकैकशोऽङ्गानि धियानुभावयेत्पादादि यावद्धसितं गदाभृतः जितं जितं स्थानमपोह्य धारयेत् परं परं शुध्यति धीर्यथा यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत स्थिरं सुखं चासनमास्थितो यतिः यदा जिहासुरिममङ्गलोकम् काले च देशे च मनो न सज्जेत् प्राणान् नियच्छेन्मनसा जितासुः मनश्च बुद्ध्यामलया नियम्य क्षेत्रज्ञयेतान् निनयेत्तमात्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो निमिषप्रभुः प्रभुः कुतो नु देवा जगतां य ईशिरे न यत्र सत्त्वन्न रजस्तमश्च न वै विकारो न महान् प्रधानम् परं पदं वैष्णवमामनन्ति तद्यन्नेति नेतीत्यतदुत्सिसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्या पुरमुं पदे पदे इत्थं मुनिस्तु परमेद्व्यवस्थितो विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्यगुदं ततो निलं स्थानेषु षट्सून्नमयेज्जितक्लमः नाभ्यां स्थितं हृद्यवरोऽप्यतस्मादुदानगत्योरसितन्नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत तस्माद्भ्रुवोरन्तरमुन्नयेत निरुद्धसप्ताश्वपथो नपेक्षः स्थित्वा मुहूर्तार्धमकुण्ठदृष्टिर्निर्भिद्य मूर्धन्विसृजेत्परङ्गतः यदि प्रयास्यत्यथ पारमेष्ठ्यं वैहायसानामुत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमामनन्ति बहिस्त्रिलोक्याः पवनान्तरात्मा न कर्मभिस्तां गतिमाप्नुवन्ति विद्यातपो योगसमाधिभाजाम् वैश्वानरं याति विहाय सा गतः सुषुम्नया ब्रह्मपथेन शोचिषा विधूतकल्कोऽथ हरेरुदस्तात्प्रयाति चक्रं नृपशंशुमारम् योऽन्तः पचति भूतानां यस्तपत्यण्डमध्यगः सोऽग्निर्वैश्वानरो मार्गो देवानां पितॄणां मुनेः देवयानं पिङ्गलाभिरहान्येति शतायुषा रात्रिरिडाभिः पितॄणां विषुवत्तां सुषुम्नया तद्विश्वनाभिन्त्वभिपद्य विष्णोरणीयसा विरजेनात्मनैकम् नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधा रमन्ते थो अनन्तस्य मुखानलेन दन्दह्यमानं सनिरीक्ष्य विश्वम् निर्याति सिद्धेश्वरजुष्टधिष्ण्यं यद्वै परार्ध्यं तदुपारमेष्ठ्यम् न यत्र शोको न जरा न मृत्युर्नाधिर्न चोद्वेगरुते कुतश्चित् यश्चित्ततोदः क्रिययानिदं विदान् दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मनापो नलमूर्ध्नि च त्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायुवात्मनाखं बृहदात्मलिङ्गम् घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या स्पर्शं त्वचैव श्रोत्रेण चोपेत्य नभो गुणं तत्प्रायेण नावृत्तिमुपैति योगी सभूतसूक्ष्मेन्द्रियसन्निकर्षात् सनातनोऽसौ भगवाननादिः मनोमयं देवमयं विकार्यं संसाद्यमत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तिम् आनन्दमानन्दमयोऽवसाने सर्वात्मके ब्रह्मणि वासुदेवे एतां गतिं भागवतो गतो यः स वै पुनर्नेह विषज्जतेऽङ्ग एते श्रुतीते नृपवेदगीते त्वयाभिपृष्टेऽथ सनातने च
ये द्वे पुरा ब्रह्मण आह पृष्ट आराधितो भगवान् वासुदेवः न ह्यतोऽन्यः शिवः पन्थाः विश्रुतः संसृताविह वासुदेवे भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्मकार्त्स्न्येन त्रिरन्वीक्ष्य मनीषया तद्धि ह्यपश्यत्कूटस्थेरतिरात्मन्यतो भवेत् भगवान् सर्वभूतेषु लक्षितश्चात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवत आत्मनः सतां कथामृतम् श्रवणपुटेषु सम्भृतम् पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम् श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणाम् ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इन्द्रमिन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीं मायान्तु श्रीकामस्तेजस्कामो विभावसुम् वसुकामो वसून् रुद्रान् वीर्यकामस्तु वीर्यदान् अन्नाद्यकामस्त्वदितिं स्वर्गकामोदितेः सुतान् विश्वान् देवान् राष्ट्रकामः साध्यान् संसाधको विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकाम इलां यजेत् प्रतिष्ठाकामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषां यजेत परमेष्ठिनम् यज्ञं यजेद्यशस्कामः कोशकामः प्रचेतसम् विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीम् धर्मार्थमुत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निरतिं त्वभिचरन् यजेत् ग्रामकामो यजेत् सोममकामः पुरुषं पुमान् अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजतामिह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतसङ्गतः ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रमात्मप्रसाद उभयत्र गुणेष्वसङ्गः कैवल्यसम्भृतपथस्त्वथ भक्तियोगः को निर्वृतो हरिकथासुरतिन्न कुर्यात् शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत्पृष्टवान् भूयो वैयासकिं ऋषिं कविम् एतच्छुश्रूषतां विद्वन्सूतनोर्हसि भाषितुम् कथा हरिगुणोदाराः सतां स्युः सदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालः क्रीडनकैः क्रीडन् कृष्णक्रीडां य आददे वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युर्हि समागमे आयुर्हरति वै पुंसामुद्यन्नस्तञ्च यन्नसौ तस्यर्थे यः क्षणो नीत उत्तमश्लोकवार्तया तरवः किन्न जीवन्ति भस्त्राः किन्न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्रामपशवोपरे श्वविड्वराहोष्ट्रखरैः स तुल्यः पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम गदाग्रजः बिलेबतोरुक्रमविक्रमान्येन शृण्वतः कर्णपुटे नरस्य जिह्वा सती दार्दुरिके वसूतन चेत्प्रगायत्युरुगाय गाथाम् भारः परं पट्टकिरीटजुष्टमप्युत्तमाङ्गन्ननमेन्मुकुन्दम्
शावौ करौ नो कुरुतः सपर्यां हरेर्लसत्काञ्चनकङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणान्तौ द्रुमजन्मभाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवच्छवो भागवताङ्घ्रिरेणुन्न जातु मर्त्योऽभिलषेत यस्तु श्रीविष्णुपद्यामनुजस्तुलस्याश्वसञ्छवो यस्तु न वेदगन्धम् तदश्मसारं हृदयं बतेदं यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेताथ मुखे विकारो नेत्रे जलं गात्ररुहेषु हर्षः अथाभिधेह्यङ्गमनोनुकूलं प्रभाषसे भागवतप्रधानः यदा ह वैयासकिरात्मविद्याविशारदो नृपतिं साधु पृष्टः सूत उवाच वैयासकेरिति वचस्तत्त्वनिश्चयमात्मनः उपधार्यमतिं कृष्णे औत्तरेयः सतीं व्यधात् आत्मजाया सुतागारपशुद्रविणबन्धुषु राज्ये चाविकले नित्यनिरूढां ममताञ्जहौ पप्रच्छचे ममेवार्थं यन्मां पृच्छथ सत्तमाः कृष्णानुभावश्रवणे श्रद्दधानो महायशाः संस्थां विज्ञाय सन्न्यस्य कर्मत्रैवर्गिकञ्च यत् वासुदेवे भगवति स्वात्मभावं दृढं गतः राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विशीर्यते मह्यं हरेः कथयतः कथाः भूय एव विवित्सामि भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरैः यथा गोपायति विभुः यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषक्तिः परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः दुर्विभाव्यमिवाभाति कविभिश्च विचेष्टितम् यथा गुणास्तु प्रकृतेर्युगपत्क्रमशोऽपि वा बिभर्ति भूरिशस्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितमेतन्मे ब्रवीतु भगवान्यथा शब्दब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने विभोः हृषीकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितयाय देहिनाम् अन्तर्ध्रुवायानुपलभ्यवर्त्मने भूयो नमः सद्वृजिनच्छिदे सतामसम्भवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानामनुमृग्यदाशुषे नमो नमस्ते स्त्वषभाय सात्वतां विदूरकाष्ठाय मुहुःकुयोगिनां निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः यत्कीर्तनं यच्छ्रवणं यदीक्षणं यद्वन्दनं यत्स्मरणं यदर्हणं लोकस्य सद्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः विचक्षणायच्चरणोपसादनात्सङ्गं व्युदस्यो भयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमन्न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः किरातहूणान्ध्रपुलिन्दपुल्कसा आभीरकङ्का यवनाश्रकादयः येन्ये च पापा यदपाश्रयाश्रयाच्छुध्यन्ति तस्मै प्रभविष्णवे नमः स एषात्मात्मवतामधीश्वरस्त्रयीमयो धर्ममयस्तपोमयः गतव्यलीकैरजशङ्करादिभिर्वितर्क्यलिङ्गो भगवान् प्रसीदताम् श्रियः पतिर्यज्ञपतिर्जगत्पतिर्धियां पतिर्लोकपतिर्धरापतिः
पतिर्गतिश्चान्धकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः यदङ्घ्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत्कवयो यथा रुचं समे मुकुन्दो भगवान् प्रसीदताम् प्रचोदिता येन पुरा सरस्वती वितन्वता जस्य सतीं स्थितिं हृदि स्वलक्षणा प्रादुरभूत् किलास्य तस्समे ऋषीणां वृषभः प्रसीदताम् भूतैर्महद्भिर्य इमाः पुरो विभुर्निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष्ट भगवान् वचांसि मे नमस्तस्मै भगवते वासुदेवाय वेधसे पपुर्ज्ञानमयं सौम्या यन्मुखाम्बुरुहासवम् एतदेवात्मभूराजन्नारदायेति पृच्छते वेदगर्भोऽभ्यधात् साक्षाद्यदाह हरिरात्मनः नारद उवाच देवदेव नमस्तेऽस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् यद्रूपं यदधिष्ठानं यतः सृष्टमिदं विभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेदभूतभव्यभवत्प्रभुः करामलकवद्विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकसृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसे तानि न पराग्भावये स्वयम् आत्मशक्तिमवष्टभ्यसूत्रनाभिरिवाक्लमः नाहं वेद परं त्वस्मान्नावरन्न समं विभो नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः स भवानचरद्घोरं यत्तपस्सु समाहितः तेन खेदयसे नस्त्वं परां शङ्कां च यच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञसकलेश्वर विजानीहि यथैवेदमहं बुद्ध्येऽनुशासितः ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं यदहञ्चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं बत तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहम् यथार्कोऽग्निर्यथा सोमो यथर्क्षग्रहतारकाः नमस्तस्मै भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां वदन्ति जगद्गुरुम् विलज्जमानया यस्य स्थातुमीक्षापथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन्न चान्योऽर्थोऽस्ति तात्त्वतः नारायणपरा वेदा देवा नारायणाङ्गजाः नारायणपरा लोका नारायणपरा मखाः नारायणपरो योगो नारायणपरं तपः नारायणपरं ज्ञानं नारायणपरा गतिः तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोऽहमीक्षयैवाभिचोदितः सत्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैस्त्रिभिरेतैरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन्यदृच्छया प्राप्तं विबुभूषुरुपाददे कालाद्गुणव्यतिकरात् परिणामस्वभावतः
कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् महतस्तु विकुर्वाणाद्रजः सत्त्वोपबृंहितात् तमः प्रधानस्त्वभवद्द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभोः तामसादपि भूतादेर्विकुर्वाणादभून्नभः तस्य मात्रा गुणः शब्दो लिङ्गं यद्द्रष्टृदृश्ययोः नभसोऽथ विकुर्वाणादभूत्स्पर्शगुणो निलः परान्वयाच्छब्दवांश्च प्राण ओजः सहो बलम् वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणादासीदम्भो रसात्मकम् रूपवत् स्पर्शवच्चाम्भो घोषवच्च तदन्वयात् विशेषस्तु विकुर्वाणाद् अम्भसो गन्धवानभूत् परान्वयाद्रसस्पर्शरूपशब्दगुणान्वितः वैकारिकान्मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्विवह्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणादिन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणस्तु तैजसौ श्रोत्रत्वघ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः य एते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदा यतननिर्माणेन शेकुर्ब्रह्मवित्तमा तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय नो भयं ससृजुर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयम् कालकर्मस्वभावस्थो जीवो जीवमजीजनत् स एष पुरुषस्तस्मादण्डन्निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षिः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः ऊर्वादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्मक्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रो व्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायाञ्जनलोकश्च तपोलोकोऽस्य नेत्रयोः मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यामतलङ्कृप्तमूरुभ्यां वितलं विभोः जानुभ्यां सुतलं कृप्तं जङ्घाभ्यां तु तलातलम् महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलम् पातालं पादतलतः इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकस्तु नाभितः स्वर्लोकः कल्पितो मूर्ध्नीति वा लोककल्पना ब्रह्मोवाच वाचो वह्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो गन्धस्य चैव हि रूपाणां तेजसां चक्षुर्दिवः सूर्यस्य चाक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभाग्यस्य च भाजनम् त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाण्युद्भिजजातीनां यैर्वा यज्ञस्तु सम्भृतः केशश्मश्रुनखान्यस्य शिलालोहाभ्रविद्युताम् बाहवो लोकपालानां प्रायशः क्षेमकर्मणाम् विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदम्
अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः शिष्ण उपस्थस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निरुतेर्मृत्योर्निरयस्य गुदस्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिमः नाड्यो नदनदीनां तु गोत्राणामस्थिसंहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदम् धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च तत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव य इमे मुनयोऽग्रजाः सुरासुरनरा नागाः खगामृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणोरगाः पशवः पितरः सिद्धा विद्याध्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तडितस्तनयित्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्च यत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठता स्वधिष्ण्यं प्रतपं प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपं स्तपत्यन्तर्बहिः पुमान् सोमृतस्याभयस्येषो मर्त्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादोऽस्य सर्वा भूतानि पुंसस्थितिविदो विदुः अमृतं क्षेममभयं त्रिमूर्ध्नो धायि मूर्धसु पादास्त्रयो बहिस्त्वासन्न प्रजानां य आश्रयाः अन्तस्त्रिलोक्यास्त्वपरो गृहमेधैर्बृहद्रुतः श्रुतिविचक्रमे विश्वक्साशनानशने उभे यदविद्या च विद्या च पुरुषस्तुभयाश्रयः तस्मादण्डाद्विराड्जज्ञे भूतेन्द्रियगुणाश्रयः तद्द्रव्यमत्यगाद्विश्वं गोभिः सूर्य इवाश्रयम् यदास्य नाभ्यान्नलिनाद् अहमासं महात्मनः नाविन्दं यज्ञसंभारान् पुरुषावयवानृते तेषु यज्ञाश्च पशवः सवनस्पतयः कुशाः इदं च देवयजनं कालश्चात्मगुणान्वितः वस्तून्योषधयस्नेहारसलोहमृदो जलम् रुचो यजूंषि सामानि चातुर्होत्रं च सत्तमा नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पः सूत्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणम् पुरुषावयवैरेतैः सम्भाराः सम्भृता मया इति सम्भृतसम्भारः पुरुषावयवैरहम् तमेव पुरुषं व्यज्ञन्तेनैवायजमीश्वरम् ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन्व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काल ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्याः क्रतुभिर्विभुम् नारायणे भगवति तदिदं विश्वमाहितम् गृहीतमायोरुगुणे सर्गादावगुणे स्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिधृक् इति ते भिहितं तात यथेदमनुपृच्छसि नान्यद्भगवतः किञ्चिद्भाव्यं सदसदात्मकम् न भारतीमेऽङ्गमृषोपलक्ष्यते न कर्हि चिन्मे मनसो मृषा गतिः न मे हृषीकाणि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवता धृतो हरिः सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनामभिवन्दितः पतिः आस्थाय योगन्निपुणं समाहितस्तन्नाध्यगच्छं यत आत्मसम्भवः नतोऽस्म्यहं तच्चरणं समीयुषां भवच्छिदं स्वस्त्ययनं सुमङ्गलम्
यस्वात्ममाया विभवं स्वयं गतो नाहन्नभस्वांस्तमथा परे कुतः नाहन्न यूयं बत तद्गतिं विदुः न वामदेवः किमुता परे सुराः यन्मायया मोहितबुद्धयस्त्विदं विनिर्मितं स्वात्मसमं विचक्ष्महे यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः न यं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मन्यात्मनात्मानं स संयच्छति पाति च विशुद्धं केवलं ज्ञानं प्रत्यक्सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयम् ऋतं विन्दन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः यदा तदैवासत्तर्कैस्तिरोधीयेत विप्लुतम् आद्योऽवतारः पुरुषः परस्य कालस्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्थास्नुचरिष्णुभूम्नः अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च स्वर्लोकपालाः खगलोकपाला नृलोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षोरगनागनाथाः ये वा ऋषीणां वृषभाः पितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्राः अन्ये च ये प्रेतपिशाचभूतकूष्माण्डयादो मृगपश्वधीशाः यत्किञ्च लोके भगवन्महस्वद् ओजःसहस्वद्बलवत्क्षमावत् श्रीश्रीविभूत्यात्मवदद्भुतार्णं तत्तत्परं रूपवदस्वरूपम् प्राधान्यतो यान् ऋषय आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्मकषाय शोषाननुक्रमिष्येत इमान् सुपेशलान् ब्रह्मोवाच यत्रोद्गतः क्षितितलोद्धरणाय बिभ्रत्क्रौडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार जातो रुचेरजनयत् सुयशाः सुयज्ञ आकूतिसूनुरमरान् अथ दक्षिणायाम् लोकत्रयस्य महती महरद्य आर्तिं स्वायम्भुवेन मनुना हरिरित्यनूक्तः जज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समन्नवभिरात्मगतिं स्वमात्रे ऊचेय आत्मशमलं गुणसङ्गपङ्कम् अस्मिन् विधूय कपिलः स्वगतिं प्रपेदे अत्रेरपत्यमभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्दिमापुरमयीं यदुहैहयाद्याः तप्तं तपो विविधलोकसि सृक्षयाम आदौ सनात्सुतपसस्तपतः सनोऽभूत् प्राक्कल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यग्जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिः स्वमूर्त्या नारायणो नर इति स्वतपः प्रभावः दृष्टात्मनो भगवतो नियमावलोपन् देव्यस्त्वनङ्गपृतना घटितुं न शेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत ते न दहन्त्यसह्यम् सोऽयं यदन्तरमलं निविशन् बिभेति कामः कथन्नु पुनरस्य मनः श्रयेत विद्धः सपत्न्युदितपत्रिभिरन्ति राज्ञो बालोऽपि सन्नपगतस्तपसेवनाय तस्मा अदाध्रुवगतिं गृणते प्रसन्नो दिव्यास्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं द्विजवाक्यवज्रनिष्पिष्टपौरुषभगन्निरये पतन्तम् ज्ञात्वार्थितो जगति पुत्रपदं च लेभे दुग्धा वसूनि वसुधा सकलानि येन नाभेरसा वृषभ आससुदेवि सूनुः यो वै चचार समदृग्हृदि योगचर्याम् यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकरणः परिमुक्तसङ्गः सत्रे ममास भगवान् हयशीर्ष एष साक्षात् स यज्ञपुरुषस्तपनीयवर्णः
छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवुरुषतीश्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधावमरदानवयूथपानाम् उन्मत्नताममृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुरविदधारगोत्रन्निद्रे क्षणोद्रिपरिवर्तकशाणकण्डुः त्रैविष्टपोरुभयहारिनृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकरालवक्त्रम् दैत्येन्द्रमाशुगदयाभिपतन्तमारात् ऊरौ निपात्य विददारनखैः स्फुरन्तम् अन्तःसरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्तार्तः आहेदमादिपुरुषाखिललोकनाथतीर्थश्रवश्रवणमङ्गलनामधेय स्मृत्वा हरिस्तमरणार्थिनमप्रमेयश्चक्रायुधः पतगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद्धस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यदिते सुतानां लोकान् विचक्रम इमान्यदथोऽधियज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याञ्चामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादशौचम् अम्भः शिवन् धृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेऽपि च शीर्षमाणम् आत्मन्यमङ्गमनसा हरये भीमेने तुभ्यं च नारदभृशं भगवान् विवृद्धभावेन साधु परितुष्ट उवाच योगम् ज्ञानं च भागवतमात्मसुतत्वदीपं यद्वासुदेवशरणा विदुरञ्जसैव चक्रं च दिक्ष्वविहतं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमं विदधत्स्वकीर्तिं सत्ये निविष्ट उशतीं प्रथयं चरित्रैः धन्वन्तरिश्च भगवान् स्वयमास देवो नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागमृतायुरवापचाद्धा आयुश्च वेदमनुषास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपहृतं महात्मा बृंहद्भृगुज्झितपथन्नरकार्तिलिप्सु उद्धन्त्यसाववनिकण्टकमुग्रवीर्यस्त्रिः सप्तकृत्व उरुधारपरश्वधेन कृत्स्नप्रसादसुमुखः कलया कलेशः इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन्वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मा अदादुदधिरूढभयाङ्गवेपो मार्गं सपद्यरिपुरं हरवद्दिधक्षोः दूरे सुहृन्मथितरोषसुशोषदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाहदन्तैर्विलम्बितककुब्जयरूढः सद्योऽसुभिः सह विनेष्यति दारहर्तुर्विस्फूर्जितैर्धनुष उच्चरितैः ससैन्यः भूमेः सुरेतरवरूथ विमर्दितायाः क्लेशव्ययाय कलयासितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलूपिकायाः त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रङ्गतान्तरगतेन दिवि स्पृशोर्वा उन्मूलनन्त्वितरथार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतोऽयपीतान् गोपांस्तु जीवयदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्वमुच्चाटयिष्यदुरगं व्यहरद्ह्रदिन्याम् तत्कर्म दिव्यमिव यन्निशि निःशयानन्दावाग्निनाशु विपिने परिदह्यमाने उन्नेष्यति व्रजमितो वसितान्तकालन्नेत्रे पिधाय्य सबलो नधिगम्य वीर्यः गृह्णीत यद्यदुपबद्धुममुष्यमाता शुल्बं सुतस्य न तु तत्तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनाः प्रतिबोधितस्य
नन्दञ्च मोक्ष्यति भयाद्वरुणस्य पाशाद्गोपान् बिलेषु पिहितान् मयसूनुना च जल्प्यावृतन्निशिशया नमतिश्रमेण लोके विकुण्ठ उपधास्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपयारिरक्षुः धर्तोच्छिलीन्ध्रमिव 7 दिनानि 7 वर्षो महीध्रमनघैककरे सलीलम् क्रीडन् वने निशिनिशाकररश्मिगौर्यां रासोन्मुखः कलपदायतमूर्च्छितेन उद्दीपितस्मररुजां व्रजसद्वधूनां हर्तुर्हरिष्यति शिरो धनदानुगस्य ये च प्रलम्बखरदर्दुरकेश्यरिष्टमल्लेभकंसयवनाः कुजपौण्ड्रकाद्याः अन्येऽपि शाल्वकपिबल्वलदन्तवक्रसप्तोक्षशम्बरविडूरथरुग्मिमुख्याः ये वा मृधे समितिशालिन आत्तचापाः काम्भोजमत्स्यकुरुसृञ्जयकैकयाद्याः यास्यन्त्यदर्शनमिता बलपार्थभीमव्याजाह्वयेन हरिणा निलयन्तदीयम् कालेन मीलितदृशामवमृश्यन् नॄणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं स हि सत्यवत्यां वेदद्रुमं विटपशो विभजिष्यति स्म देवद्विषान्निगमवर्त्मनि विष्ठितानां पूर्भिर्मयेन विहिताभिरदृश्यमूर्तिः लोकान् घ्नतां मतिविमोहमतिप्रलोभं वेषं विधाय यदभाषत औपधर्म्यम् यर्ह्यालयेष्वपि सतान्न कथा हरे स्युः पाषण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वधावषडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान्युगान्ते सर्गे तु योऽहमृषयो नवये प्रजेशास्थानेऽथ धर्ममखमन्वमरावनीशाः अन्ते त्वधर्महरमन्युवशासुराद्याः माया विभूतय इमाः पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनाङ्कतमोर्हतीह यः पार्थिवान्यपि कविर्विममे रजांसि चस्कम्भयस्वरभसा स्खलितं त्रिपृष्ठं यन्मान्निशाम्य सदनादुरुकम्पमानम् नान्तं विदाम्यहममी मुनयः प्रजेशाः मायाबलस्य पुरुषस्य कुतो परे ये गायन् गुणान् दशशतानन आदिदेवः शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकम् ते वै विदन्त्यतितरन्ति च देवमायान्नैषां ममाहमिति धीष्वसृगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवानथ दैत्यवर्यः पत्नी मनोः स च मनुस्तदपत्यभूताः प्राचीनबर्हिर्भुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविदेहगाधिरघ्वम्बरेशसगरा गयनाहुषाद्याः मान्धात्रलर्कशतधन्वनरन्ति देवदेवं व्रता बलिरमूर्तरयो दिलीपः सौभर्युदङ्कशिबिदेवलपिप्पलादाः सारस्वतोद्धवपराशरभूरिषेणाः येन्ये विभीषणहनूमदुपेन्द्रदत्तपार्थार्ष्टिषेण विदुरश्रुतदेवमुख्याः ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहूणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षाः तिर्यग्जना अपि किमुः श्रुतधारणा ये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वम् शब्दो न यत्र पुरुकारकवाङ्क्रियार्थो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद्विदुरजस्रसुखं विशोकम् संयन्निशाम्य यतयो यमलोकहेतुञ्जह्युः सुधामिव निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान्यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धः देहे स्वधातु विगमे तु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यतेजः सोऽयन्तेऽभिहितस्तात भगवान् विश्वभावनः समासेन हरेर्नान्यदन्यस्मात् सदसच्च यत्
इदं भागवतन्नाम यन्मे भगवतोदितम् सङ्ग्रहोऽयं विभूतीनां तदेतद्विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधार इति सङ्कल्प्य वर्णय नृजन्मनि न तुष्येत किं फलं यमनश्वरे कृष्णे यद्यपवर्गेशे भक्तिः स्यान्नानपायिनी किं स्याद्वर्णाश्रमाचारैः किं दानैः किं तपश्रुतैः सर्वाघघ्नोत्तमश्लोकेन चेद्भक्तिरधोक्षजे मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदां वर हरेरद्भुतवीर्यस्य कथा लोकसुमङ्गलाः प्रथयस्व महाभाग यथाहमखिलात्मनि कृष्णे निवेश्य निस्सङ्गं मनस्त्यक्ष्ये कलेवरम् शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितम् कालेनानतिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहम् धुनोति शमलं कृष्णः सलिलस्थं यथा शरत् धौतात्मा पुरुषः कृष्णपादमूलं न मुञ्चति मुक्तसर्वपरिक्लेशः पान्थः स्वशरणं यथा यदधातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद्यदुदरात् पद्मं लोकसंस्थानलक्षणम् यावानयं वै पुरुष इयत्तावयवैः पृथक् तावानसाविति प्रोक्तस्तथावयववानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपन्नाभिपद्मसमुद्भवः स चापि यत्र पुरुषो विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेशस्येते सर्वगुणाश्रयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रुमः यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवच्छब्द आयुर्मानं च यत्कृतम् कालस्यानुगतिर्यातु लक्ष्यतेऽन्वी महत्यपि यावतीः कर्मगतयो यादृशीर्द्विजसत्तमा यस्मिन् कर्म समावापो यथा येनोपगृह्यते गुणानां गुणिनां चैव परिमाणं सुविस्तरम् भूपातालककुव्योमग्रहनक्षत्रभूभृताम् सरित्समुद्रद्वीपानां सम्भवं चैतदोकसाम् प्रमाणमण्डकोशस्य बाह्याभ्यन्तरवस्तुनः महताञ्चानुचरितं वर्णाश्रमविनिर्णयम् अवतारानुचरितं यदाश्चर्यतमं हरेः युगानि युगमानं च धर्मो यश्च युगे युगे नृणां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मः कृच्छ्रेषु जीवताम् तत्त्वानां परिसङ्ख्यानं लक्षणं हेतुलक्षणम् पुरुषाराधनविधिं योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिं लिङ्गभङ्गं च योगिनाम् वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्भवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः यो वानुषयिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षश्च व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य च यथा मायामुदास्ते साक्षिवद्विभुः
सर्वमेतच्च भगवान् पृच्छतो मेऽनुपूर्वशः तत्त्वतोऽर्हस्युदाहर्तुं प्रपन्नाय महामुने अत्प्रमाणं हि भवान् परमेष्ठी यथात्मभूः अपरे ह्यनुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतम् न मे सवः परायन्ति ब्रह्मन्ननशनादमी पिबतोच्युतपीयूषं त्वद्वाक्याद्धिविनिःसृतम् सूत उवाच स उपामन्त्रितो राज्ञा कथायामिति सत्पतेः ब्रह्मरातो भृशं प्रीतो विष्णुरातेन संसदि आह भागवतन्नाम पुराणं ब्रह्मसंहितम् ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते यद्यत्परीक्षिदृषभः पाण्डूनामनुपृच्छति आनुपूर्व्येण तत्सर्वमाख्यातुमुपचक्रमे श्रीशुक उवाच आत्ममायामृते राजन्परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्ने द्रष्टुरिवाञ्जसा बहुरूप इवा भाति मायया बहुरूपया रममाणो गुणेष्वस्या ममाहमिति मन्यते यर्हि चायं महित्वे स्वे परस्मिन् कालमाययोः रमते गतसम्मोहस्त्यक्त्वोदास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवानृतं ब्रह्मणे दर्शयद्रूपमव्यलीकव्रतादृतः स आदिदेवो भजतां परो गुरुस्वधिष्ण्यमास्थाय सिसृक्षयैक्षत तान्नाध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् सञ्चिन्तयन् व्यक्षरमेकदाम्भस्युपाशृणोद्विर्गदितं वचो विभुः स्पर्शेषु यत् षोडशमेकविंशन्निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्तृदिदृक्षया दिशो विलोक्य तत्रान्यदपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्ट इवादधे मनः दिव्यं सहस्राब्दममोघदर्शनोजितानिलात्मा विजितो भयेन्द्रियः अतप्यतस्माखिललोकतापनं तपस्तपीयां स्तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परन्न यत्पदम् व्यपेतसङ्क्लेशविमोहसाध्वसं सन्दृष्टवद्भिर्विबुधैरभीष्टुतम् न वर्तते यत्र रजस्तमस्तयोः सत्त्वं च मिश्रन्न च कालविक्रमः न यत्र माया किमुता परे हरेरनुव्रता यत्र सुरासुरार्चिताः श्यामावदाताः शतपत्रलोचनाः पिशङ्गवस्त्राः सुरुचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणिप्रवेकनिष्काभरणाः सुवर्चसः प्रवालवैदूर्यमृणालवर्चसां परिस्फुरत्कुण्डलमौलिमालिनाम् भ्राजिष्णुभिर्यः परितो विराजते लसद्विमानावलिभिर्महात्मनाम् विद्योतमानप्रमदोत्तमाभिः स विद्युदभ्रावलिभिर्यथा नभः श्रीर्यत्र रूपिण्युरुगायपादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्खश्रितायाः कुसुमाकरानुगैर्विगीयमाना प्रियकर्म गायति ददर्श तत्राखिलसात्वतां पतिं ह्यः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबलार्हणादिभिः स्वपार्षदमुख्यैः परिसेवितं विभुम् भृत्यप्रसादाभिमुखं दृगासवैः प्रसन्नः सारुणलोचनाननम् किरीटिनं कुण्डलिनं चतुर्भुजं पीतांशुकं वक्षसि लक्षितं श्रिया अध्यर्हणीयासनमास्थितं विभुं वृतं चतुष्षोडशपञ्चशक्तिभिः युक्तं भगैस्वैरितरत्र चाध्रुवैः स्व एव धामन् रममाणमीश्वरम् तद्दर्शनाह्लादपरिप्लुतान्तरो हृष्यत्तनुः प्रेमभराश्रुलोचनः ननामपादाम्बुजमस्य विश्वसृक्यत्पारमहंस्येन पथाधिगम्यते तं प्रीयमाणं समुपस्थितं कविं प्रजाविसर्गे निजशासनार्हणम् बभाष ईषत्स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाः करे स्पृशन्
भगवानुवाच त्वया हन्तोषितः सम्यग्वेदगर्भसि सृक्षया चिरं भृतेन तपसा दुस्तोषः कूटयोगिनाम् वरं वरय भद्रन्ते वरेशं माभिवाञ्छितम् सर्वश्रेयः परिश्रामः पुंसां मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनम् यदुपश्रुत्य रहसि चकर्थपरमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षादात्माहं तपसो नघ सृजामि तपसैवेदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुस्तरं तपः ब्रह्मोवाच भगवन् सर्वभूतानामध्यक्षोऽवस्थितो गुहाम् वेदह्यप्रतिरुद्धेन प्रज्ञानेन चिकीर्षितम् अथापि नाथमानाय नाथनाथय नाथितम् परावरे यथारूपे जानीयान्ते त्वरूपिणः यथात्ममाया योगेन नानाशक्त्युपबृंहितः विलुम्पन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभिर्यथोर्णुते तथा तद्विषयान् धेहि मनीषां मयि माधव भगवच्छिक्षितमहङ्करवाणिह्यतन्द्रितः नेहमानः प्रजासर्गं बध्येयं यदनुग्रहात् यावत् सखा सख्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्धमदोजमानिनः भगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाणगदितं मया यावानहं यथा भावो यद्रूपगुणकर्मकः तथैव तस्य विज्ञानमस्तु ते मदनुग्रहात् अहमेवासमग्रे च नान्यद्यत्सदसत्परम् पश्चादहं त्वमेतच्च यो वशिष्येत सोऽस्म्यहम् ऋतेऽर्थं यत्प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायां यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेषु च प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यन् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा एतन्मतं ममातिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित् शुक उवाच सम्प्रदर्शैवमजनो जनानां परमेष्ठिनः पश्यतस्तस्य तद्रूपमात्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये वहिताञ्जलिः सर्वभूतमयो विश्वं ससर्जेदं सपूर्ववत् प्रजापतिर्धर्मपतिरेकदा नियमान्यमान् भद्रं प्रजानामन्विच्छन्नातिष्ठत्स्वार्थकाम्यया तन्नारदः प्रियतमो रिक्थादानामनुव्रतः शुश्रूषमाणः शीलेन प्रश्रयेण दमेन च मायां विविदिषुर्विष्णोः मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टन्निशाम्य पितरं लोकानां प्रपितामहम् देवर्षिः परिपप्रच्छ भवान्यन्मानुपृच्छति तस्मा इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् नारदः प्राह मुनये सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमं व्यासायामित तेजसे यदुताहं त्वया पृष्टो वैराजात्पुरुषादिदम् यथासीत्तदुपाख्यास्ये प्रश्नानन्याश्च कृत्स्नशः श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः
मन्वन्तरेशानुकथानिरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणम् वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियधियाञ्जन्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद्विसर्गः पौरुषः स्मृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्मा ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिनाम् पुंसामीशकथा प्रोक्ता नानाख्यानोपबृंहिताः निरोधोऽस्यानुशयनमात्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतस्तत्रयमीयते साश्रयः परं ब्रह्म परमात्मेति शब्द्यते आध्यात्मिको यः पुरुषः सोऽसावेवाधिदैविकः यस्तत्रोभयविच्छेदः स स्मृतो ह्याधिभौतिकः एतदेकतमाभावे यदा नोपलभामहे त्रितयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो यनमन्विच्छन्नपोस्राक्षीच्छुश्रुचीः तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वमन्विच्छन्योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रिधा अधिदैवमथाध्यात्ममधिभूतमिति प्रभुः पुनस्तत्पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशे पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानभूत् अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपता क्षुत्रुडन्तरा जायते विभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वै तस्य शुचिरन्निरोधः समजायत नासिके निरभिद्येतान् दोधूयति न भस्वती तत्र वायुर्गन्धवहो घ्राणो नसि जिघृक्षतः यदात्मनि निरालोक आत्मानं च दिदृक्षतः निर्भिन्ने अक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिरात्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येतान् दिशः श्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्यलघुगुर्वुष्णशीतताम् जिघृक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्व्याप्तस्त्वचा लब्धगुणावृतः हस्तौ रुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलवानिन्द्र आदानमुभयाश्रयम् गतिं चिकीर्षतः पादौ रुरुहातेऽभिकामतः पद्भ्यां हव्यं स्वयं यज्ञः कर्म यत्क्रियते नृभिः निरभिद्यत शिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभिद्यत वै गुदम् ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिसृक्षोः पुरः पुर्यान्नाभिद्वारमपावृतम् ततोपानस्ततो मृत्युः पृथक्त्वमुभयाश्रयम् आदित्सोरन्नपानानाम् असृक्कुक्ष्यन्त्रनाडिके
नद्यः समुद्राश्च तयोस्तृप्तिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायां हृदयन्निरभिद्यत ततो मनश्चन्द्र इति सङ्कल्पः काम एव च त्वक्चर्ममांसरुधिरमेदो मज्जास्थिधातवः भूम्यप्तेजोमयाः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलन्ते व्याहृतं मया मह्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतममव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसोः परम् अमुनी भगवद्रूपे मया ते ह्यनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्माकर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषानपि मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् विविधाश्चतुर्विधाश्चान्ये जलस्थलनभौकसः कुशलाकुशलमिश्राणां कर्मणां गतयस्त्विमाः सत्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्येकैकशो राजन् भिद्यन्ते गतयस्त्रिधा यदैवैकतमोऽन्याभ्यां स्वभाव उपहन्यते तदैवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यन्नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियच्छति तत्काले घनानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परं द्रष्टुमर्हन्ति सूरयः न चास्य जन्म कर्माणि परस्य न विधीयते कर्तृत्वं प्रतिषेधार्थं माययारोपितं हि तत् अयन्ते ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहम् यथा परस्ताद्व्याख्यास्ये पाद्मं कल्पमिमं शृणु शौनक उवाच यदाहनो भवान् सूतक्षत्ता भागवतोत्तमः चचारतीर्थानि भुवस्त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसम्भवः यद्वा स भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहिणस्तदिदं सौम्य विदुरस्य विचेष्टितम् बन्धुत्यागनिमित्तं च यथैवागतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवादीन्महामुनिः तद्वोऽभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः